तारके किशोरचन्द्रशेखरे रति प्रतिक्षणं मम धराधरेन्द्रनन्दिनी विलासबन्धुबन्धुरस्फुरद्दिगन्तसन्तति प्रमोदमान मानसे कृपाकटाक्षधोरणि निरुद्धदुर्धरापदि क्वचिद्दिगम्बरे मनोविनोद मे तु वस्तुनि जटाभुजङ्गपिङ्गलस्फुरत्फणामणिप्रभा कदम्बकुङ्कुमद्रवप्रलिप्तदिपर्तभूतभर्तरि सहस्रलोचनप्रवृद्धशेषलेखशेखरा प्रसूनिधूलिधोरणि विधूसराङ्गपीठभूभुजङ्गराजमालया निबद्धजाटजूटका श्रियै जायतं चकोरबन्धुशेखरं ललाटचत्वरज्वलं धनञ्जयस्फुलिङ्गवालिपीतपञ्चसायकं नमन्निलिम्पनायकं सुधामयूखलेखया विराजमानशेखरं महाकपालिसम्पदे शिरोजटानमस्तुना करालभालपट्टिका।